विश्वास सेवानिर्वृत चेतसे तपश्चरणशीलाय योगीशायास्तु मंगलम् साधकव्याज संदिष्ट सर्वाम्नाय सुवर्त्मने सर्वतन्त्र स्वतन्त्राय नित्यसिद्धाय मंगलम् तपसि ब्रह्मचर्ये च या स्वस्य सहधर्मिणे तस्या श्रीशारदा देव्या भद्रे भवतु मङ्गलम् तोतापुरीयति प्राप्त चरमाश्रमहेतुके समाधौ निर्विकल्पाख्ये सुदीर्घस्थाय मङ्गलम् स्थिताय मातुरादेशात् जगदुद्धारकारणात् पूर्णान्तास्थितो भावन् मुखे भवतु मङ्गलम् पश्यते मातरं स्त्रीषु हृत्पिण्डं काञ्चनं तथा सर्वभूतेषु च ब्रह्मा मायातीताय मङ्गलम् सदारोऽपि विरक्तानां यतीनां पुरतस्तु यः सदाशिवस्वरूपाय तस्मै भवतु मङ्गलम् ब्रह्मानन्दादि चर्चिष्य गणपूज्यपदायते देशोद्दीपात्मबोधाय परहंसाय मङ्गलम् गर्जद्वेदान्तसिंहेन
तस्मै श्री गुरवे नमः। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। पवित्रं चरितं यस्याः पवित्रं जीवनं तथा पवित्रता स्वरूपिण्यै तस्यै कुर्मो नमो नमः। तस्यै कुर्मो नमो नमः। तस्मै तस्यै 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 कुर्मो नमो नमः। तस्मै అంటే అది పుల్లింగం, తస్యై అంటే స్త్రీలింగం. ఇది శారదా అమ్మవారికి మంత్రం. నమః శ్రీయతిరాజాయ नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे वक्रतुण्ड महाकाय सूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। सरस्वती नमस्तुभ्यं सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। नमस्ते शारदे देवी काश्मीरपुरवासिनी त्वामहं प्रार्थये नित्यम् त्वामहं प्रार्थये नित्यम् विद्यां बुद्धिं च देहि मे। वसुदेवसुतं देवं कंसचाणूरमर्दनम् देवकी परमानन्दम् कृष्णं वन्दे जगद्गुरुम्। मूकं करोति वाचालम् मूकं करोति वाचालम् पङ्गुं लङ्घयते गिरिम् पङ्गुं लङ्घयते
पङ्गुं लङ्घयते गिरिम् पङ्गुं लङ्घयते गिरिम् यत्कृपातमहं वन्दे परमानन्दमाधवम् नत्वहं कामये राज्यम्
straight. Ganesha Sharanam, Sharanam Ganesha. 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 Ganesha Sharanam. Just read it. Ganesha Sharanam, Sharanam Ganesha. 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 Sharanam Ganesha. Sharanam Ganesha. Sharanam Ganesha. ಇವಾಗ ನಮ್ಮ ಬಳಿ ವಿವೇಕಾನಂದ, ವಿವೇಕಾನಂದ. Vivekananda, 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 Sadguru Swami Vivekananda. Sadguru Swami Vivekananda. Veera Sannyasi Vivekananda. Veera Sannyasi Vivekananda. Shata Pranam
विवेकानंद वीर सन्यासी विवेकानंद शत प्रणाम चरणारविंद शत प्रणाम चरणारविंद विवेकानंद विवेकानंद विवेकानंद